विद्यमासामलां ज्येष्ठालक्ष्मीर्नाशयाम्यहम् अरुणगमनवर्धितधर्मान्निर्णयमे गृहात् ब्रह्मद्वारान्दराधर्षान्नित्यपुष्टान्तरीशने ईश्वरेको सर्वभूतान्तामिहोपक्वन्तैश्वर्यम् मनसक्तात्माको बिम्बातः सत्यवशीमहे पशूनां रूपमन्नश्रमयिश्रेश्वरदान्ततः कर्तकेन प्रजाभूतामियसम्भवकर्तमा श्रियं वासयमे कुले मातरं पद्ममालिनीम् आपस्वदन्तु स्निग्धालयक्रियतमे गृहे यदुदेवीं मातरं श्रियं वासयमे कुले आत्रां पुष्करणीं पुष्टं सुवर्णान्योदमालिनीं सूर्यां हिरण्मयीं जातवेदमानः आर्द्राण्यकरणीं निष्ठिर्मुङ्गमाने चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमानः तां मानः जातवेदलक्ष्मीमदगामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्योश्वान इन्द्रोयं पुरुषानहं महादेव्यै च विद्महे स्वपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्। हनुमत् लक्ष्मण सीता समेत रामचंद्र